ततो विरोधे देवानां दानवानां च भारत दितिर्विनष्टपुत्रा वैतोषयामास कश्यपम् तां कश्यपः प्रसन्नात्मा सम्यगाराधितस्तथा तया वरेण छन्दयामास सा च वव्रे वरं ततः पुत्रमिन्द्रावधार्थाय समर्थममितौजसं स च तस्यै वरं प्रादात् पार्थिवं प्रार्थितं सुमहातपः दत्त्वा च वरमव्यग्रे मारीचस्तामभाषत भविष्यति सुतस्तेयं यद्येवं धारयिष्यसि इन्द्रं सुतो निहन्ता ते गर्भं वै शरदांसतं यदि धारयसे शौचं तत्परा व्रतमास्थिता तथेच्चभीतो भर्ता तया देव्या महातपाः धारयामास गर्भं तु शुचिस्सा वसुधाधिपा ततोऽभ्युपागमद्दित्यां गर्भामाधाय कश्यपः रोचयन्वै गुणश्रेष्ठं देवानां ममितौजसां तेजः संभृत्य दुर्धर्षम् अवज्य ममरौ ममरैरपि जगामपर्वतायैव तपसे संसितव्रतः तस्याश्चैवान्तरप्रेप्सुः अभवत्पाकशासनः ऊने वर्षसते चास्याः सदस्यान्तरमच्युतः अकृत्वा पादयोः शौचं दितिशयनमाविशत् निद्राञ्च कारयामास तस्याः कुक्षिं प्रविश्य सः वज्रपाणिस्ततो गर्भं सप्तधातं न्यकृन्तत सपाक्षमानो वज्रेण गर्भस्तु पुरुरोदः मारोदीरिति तं शक्रः पुनः पुनस्तथा ब्रवीत् सोऽब्रवत् सप्तधा गर्भस्तमिन्द्रो रुषितः पुनः एकैकं सप्तधा चक्रे वज्रेणैवारिकर्षणः मारुतो नाम देवास्ते बभूवुर्भरतर्षभा यथैवोक्तं मघवता तथैव मरुतो भवतु दैवा एके एकोनपञ्चाशत् सहाया वज्रपाणिनः तेषामेवं प्रवृद्धानां भूतानां जनमेजय रोचयन्वै गुणश्रेष्ठं देवानामभितौजसां निकायेषु निकायेषु हरिः प्रादात् प्रजापतीन् क्रमशस्तानि राज्यानि पृथुपूर्वाणि भारत स हरिः पुरुषो वीरः कृष्णो जिष्णुः प्रजापतिः पर्जन्यस्तपनो व्यक्तस्तस्य सर्वमिदं जगत् भूतसर्गमिदं सम्यक् जन जानतो भरतर्षभा मारुतांशुभं जन्म शृण्वतः पठतोऽपि वा नावृत्तिभयमास्तीह नावृत्तिभयमस्तीह परलोकभयं कुतः इति श्रीमहाभारते अखिलभागे हरिवंशे हरिवंशमहापर्वणि हरिवंशपर्वणि मरुदुत्पत्तिकथने तृतीयोऽध्यायः समाप्तः सर्वं श्रीकृष्णार्पणमस्तु तत् ॐ तत्सत्।